रामजयम् आदित्यहृदयं संकल्पं मम चिन्तित मनोरथ आव्याप्त्यार्थम् आदित्यहृदय स्तोत्र महामंत्र जपं करिष्ये। न्यासम् ओम अस्य श्री आदित्यहृदय स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः श्री सूर्य नारायणो देवतः निरद्दाशसो विघ्नदया सर्वत्र जयसिद्धर्थे जपे विनियोदः। ध्यानं जयति जयति सूर्यः सप्तलोकैकदीपकिरणमृतिदाप सर्वदुःखस्य हर्ता अरुणकिरण कंससादिरादित्यमूर्तिः परमदिव्यग भास्करत्वं नमामि। ततो युद्धपरिश्रान्तं स्मरेत् चिन्तया स्थितं रावणं चाक्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैजस्य समागम्य दृष्टुमभ्यागतो रणम् उभागम्य प्रवित्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाभागो शृणुकुक्यं सनातनं येन सर्वान् नरीन् वस्ला समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावकं जपेन्नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रशमनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्दं समुत्यन्दं देवासुरनमस्कृतं पूजयस्व विवस्वन्दं भास्करं भुवनेश्वरं सर्वदेवोत्मको येषो तेजस्वी रश्मिभावनः। एष देवसुरगणान् लोकान् पादीकबस्तिभिः एष ब्रह्मा स विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो दननकालो यमः सोमो यप्पाम्पतिः पितरो वसवस्सात्यो यश्विनो मरुदो मनुगु वायुर्वह्निः प्रजा प्राणः ऋतकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा कवस्तिमान् स्वर्णशत्रुषो भानु हिरण्यरेदो दिवाकरः हरिदस्वत्सहस्राक्षी सप्तसप्तिभिर्मरीचिमान् तिमरत्मदनः शम्भु द्रष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भो अदिते पुत्रः संगः शिशिरनाशनः व्यामनादस्तमो वेदी ऋग्यजुस्सामपारगः गणविष्टरबरां मित्र विन्ध्यवीधि ब्लवङ्गमगधिपीमण्डले मृत्युबिङ्गलः सर्वत्तापनः कविर्विश्वो मगा तेजो रक्तः सर्वोद्भवोद्भवः नक्षत्रग्रहधाराणाम् अधिपो विश्वभावनः तेजसा बभि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय किरये पश्चिमायात्रये नमः ज्योतिर्गणनां पतये दिनाधिपतये नमो नमः जयाय जयभद्राय हरिशिवाय नमो नमः सहस्रांशो आदित्यायै नमो नमः नमो बुक्राय वीराय सारंगाय नमो नमः नमो पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशो नाशुदेशाय सूर्याय आदित्यवर्षसे भास्वते सर्वभक्षाय रौद्राय विभूषुते नमः तमोघ्नाय इमग्नाय चतुर्घ्नायामिदात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तसाभीकरापाय वन्नये विश्वकर्मिणे नमस्तमोभिनिघ्नाय ऋषये लोकसाक्षिणे तायत्तेषु वैभूतं तथैव शुचि प्रभुः भायत्तेषु तपत्तेषु वर्तत्तेषु कबस्तिभिः एष सप्तेषु जागर्दिभूतेषु परिनिष्ठितः एष शैवोनिकोत्रं स फलं शैवोनिकोत्रिणां वेदान्तकृतवत्सैव कृतूनां बलमेव च
यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मा भर्तृकेषु कान्तारेषु भयेषु कीर्तयत् पुरुषत् कच्चित् नावसैतति राघवग पूजयस्वेनमेकारो देवदेवं जगत्पतिम् एतत्त्रिकुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् शने महाभागो रावणं त्वं वधिष्यसि एवमुक्तो तदागस्यो जगामस्य यथागतम् एदं श्रुत्वा महातेजो नष्टशोको भवत्तदा तारयामास सुप्रीता राघवत्प्रियतात्मवान् आदित्य प्रेष्य जप्त्वा तु परम हर्षमाप्नुवान् तिरिरासं शशिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेष्य हिष्टात्मा युद्धाय समुपागमत् सर्वयत्तेन मगतो वदेदशत्रुदोऽभवत् अधरवरविदत् निरीक्ष्य रामं मुदितमनः परमं प्रयुष्यमानः निशशरपदी संशयं विदित्वा सुरगणमध्यगदोत् वसत्वरेदि इति आर्ष्य श्रीमन् रामायण वाल्मीकि आदिकाव्य युद्धकाण्ड सप्तोत्तरशतमः सर्गः श्री आदित्य हृदय स्तोत्रं सम्पूर्णम्।